कमलेभ्यो नमः। ध्येयं सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजा सरसन्निविष्टा केयूरवान् मकरकुण्डलवान् किरीटे हारे हिरण्मयवपूधृतशङ्खचक्र शशङ्खचक्रं शकरीटकुण्डलं शपीतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकोस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। ओम ह्रीं ओं वायों सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाता स भूमिको सर्वतः स्मृत्वा त्यातिष्ठता सांगुलं पुरुष वेदज्ञो सर्वं यद्भूतं यच्च भाव्यं माहुतामृततपसेस नो यदन्नेनातिरोहति एतावानस्य महिमात् ज्यायास्य पुरुषः पादस्य वसवाभूता नेत्रिपादस्यामृतं देवे त्रिपादूर्ध्व उदयत्पुरुषः पादोसेहा भवत् पुनः तत् विश्वं व्यक्रामत्सासनानसने अभिततोऽप्पिरा दजायतप्पिराजो अधिपुरुषः स जातो वत्यरिच्यता पश्चाद्भूमिमथो पुरः तस्मादज्ञा सर्वभूतरिचः शामानि जज्ञिरे छन्दा गुंसे जज्ञिरे तस्मा ध्याजुस्तस्मादजायत तस्मा अजायन्त केचो भयादतः गावोह जज्ञिरे तस्मा जाता अजावयः तं जज्ञं बर्हि गिप्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्चय यत्पुरुषं व्यददुः कलिदाभ्यकल्पयन्नामुखं किमस्य शेत्किं बाहु किमूरुपादा उच्येते ब्राह्मणो शमुखमासीर्बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पदव्यागुं शूद्रो वजायत चन्द्रमा मनसो जातजगशोः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणस्य मुखादग्निरजायतनाभ्या आसेदन्तरिक्षगोशीर्ष्णोद्योः शमवर्तता पदभ्यां भूमृदिशः श्रोत्रा तथा लोकान् न कल्पयन्न यत्पुरुषे नः विखा देवा यज्ञमतत्पदपसन्तोष्यासि राज्यं ग्रीक्ष्म इदमः सरद्धविः सप्ता शासन् वरिधय स्त्रीः सप्त समितः कृताः देवा यद्यज्ञं तन्पान अवदनं पुरुषं पशुं मा जगनेन यज्ञमयजन्त देवास्था निर्धर्माणि प्रथमानि आसन्नते हनकं महिमानः शशन्त यत्र पूर्वे साध्या शान्ति देवाः। ओं ह्रीं ओं वायों स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टाने मेहे स्वस्ति न बृहस्पतिर्दधातु प्रेषादशवा मरुतः पुष्णिमातरः शुभं यावानो विदधते खुजगमयः अग्निर्जिह्वां मनवः सूर्यचक्षस विश्वेनो देवाय वसागमन्यः भद्रं कर्णेभिः शृणुयाम देव भद्रं पश्येमाक्षभिर्यजतराः स्थिरैरङ्गे तुष्टुवागुं सस्तनो भ्रियसे महिते वहितां यदायुः शतमिन्नु शरदो अन्ति देव यत्रा नश्चकरा जरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारे रेखता युर्गन्तोः
आदिते द्यौरादितिरन्तरिक्षमादिते माता स पिता स पुत्रः विश्वे देवा आदितेः पंचजना आदितिज्यार्तमदिति जनितवाम दीर्घायुस्त्वाय बलाय वर्चसे सुप्रजास्त्वाय सहसा अथो जीव शरदः शतम् ओम द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो वयं नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु प्रारम्भे कर्मणि निर्विघ्नतास्तु श्रीमन्महागणाधिपतये नमः श्रीलक्ष्मीनारायणाभ्यां नमः ओम उमामहेश्वराभ्यां नमः ओम बालेहिरण्यगर्भाभ्यां नमः ओम सजे पुरन्दराभ्यां नमः ओम मात्रे पित्रे चरणकमलेभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्रामदेवताभ्यो नमः ओम वास्तुदेवताभ्यो नमः ओम स्थानदेवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम सद्ये बुद्धे सहिताय श्रीमन्महागणाधिपतये नमः एतत्कर्म प्रधान देवताभ्यो नमः श्रीमन्नारायणाय नमः सुमुखश्चये कदन्तस्य कपिलो गजकर्णका लंबोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजानन ओम विश्वेशम्माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानी मणिकर्णिकां विनायकं गुरुं भानु ब्रह्म विष्णु महेश्वर सरस्वती प्रणम्यादो सर्वकामार्थसिद्धये तीक्ष्णदंष्टमहाकाय कल्पां तदहनो पमा भैरवाय नमस्तुभ्यम् अनुज्ञादातुमर्हसि श्रीविष्णुशरणं वन्दे तुलसी मञ्जरे युतं गयां फलगोदकं पुण्यम् आदित्यं श्रीमहेश्वरं गणेशं शीतलां गौरीं मङ्गलां शिखरस्थितां प्रणश्यन्ते तयः सर्वा सर्वेषां सुप्रसादतः वक्रतुण्डमहाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शान्तिः शान्तिः सुशान्तिर्भवतु सुशांतिर्भवतु। सभी देवताओं का आराधन करते हुए सर्वत्र सुख शांति और समृद्धि की अभी कामना आपने करते हुए मंगलाचरण सुना। चलिए अगले कार्यक्रम हम